गुरुकुमारः उपवने कन्दुके क्रीडन् क्रीडासमये अकस्मात् कन्दुकं कूपे अपतत्। कुमारः कूपात् कन्दुकं निष्कासयितुं बहु प्रयत्नं कृतवान्, किन्तु सफलतां न प्राप्तवान्। तस्मिन्नेव समये तत्र द्रोणाचार्यः समागतः। कुमारान् खिन्नं दृष्ट्वा प्रश्नं कृतवान् यत् कश्चित् बालकः कूपे अपतत् किम्? तदा अर्जुनः कथयति, हे ब्राह्मणदेव, अस्माकं कन्दुकं कूपे अपतत्। तदा द्रोणाचार्यः कथयति, क्षत्रियः भूत्वा एकस्य कन्दुकस्य रक्षणं न कर्तुं शक्नुवन्ति तर्हि देशस्य रक्षणं कथं करिष्यन्ति? युधिष्ठिरः कथयति, हे ब्राह्मणदेव, किं भवान् कन्दुकं निष्कासयितुं शक्नोति? द्रोणाचार्यः सरकण्डान् आनेतुं कुमारान् प्रेषयति। द्रोणाचार्यस्य कृते स्वविद्यायाः प्रदर्शनं कृत्वा कुमारान् मोहयितुम् उत्तमः अवसरः आसीत्। द्रोणाचार्यः सरकण्डैः भेदनं कृत्वा कूपात् कन्दुकं निष्कासयति। एकैकस्य सरकण्डप्रहारस्य लक्ष्यभेदनं दृष्ट्वा महत् आश्चर्यम्। कूपात् कन्दुकं निष्कास्य कुमारेभ्यः ददाति। तस्य अप्रतिम लक्ष्यभेदनं धनुर्वेदज्ञानं च दृष्ट्वा कुमाराः आश्चर्यचकिताः भवन्ति। ओहो, एतादृशः धनुर्ज्ञाता कदापि जीवने न दृष्टः। कः एषः? कुतः? ततः अर्जुनः साक्षात् भीष्मस्य